शिव उवाच शृणुदेवि प्रवक्ष्यामि कुञ्चिकास्तोत्रमुत्तमम् येन मन्त्रप्रभावेन चण्डी जापः शुभो भवेत् न कवचम् नागदा स्तोत्रम् कीलकम् न रहस्यकम् न सूक्तम् नाभिध्यानम् च नन्यासो न च वार्चनम् कुञ्चिकापाठमात्रेण दुर्गापाठफलम् लभेत् अतिगुह्यतरम् देवि देवानामपि दुर्लभम् गोपनीयम् प्रयत्नेन स्वयोनिरिव पार्वती मारणम् मोहनम् वश्यम् सम्भनोच्चाटनादिकम् पाठमात्रेण संसिद्ध्येत् कुञ्चिकास्तोत्रमुत्तमम् ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे ॐ ग्लौं हुं क्लीं जूं सः ज्वालय ज्वालय ज्वल ज्वल प्रज्वल प्रज्वल ऐं ह्रीं क्लीं चामुण्डायै विच्चे ज्वलहं सं नं क्षं फट् स्वाहा नमस्ते रुद्ररूपिण्यै नमस्ते मधुमर्दिनि नमः कैटभहारिण्यै नमस्ते महिषार्दिनि नमस्ते शुम्भहन्त्रे च निशुम्भासुरघातिनि जागृतम् हि महादेवि जपम् सिद्धम् कुरुष्व मे ऐङ्कारी सृष्टिरूपायै क्लीङ्कारी प्रतिपालिका क्लीङ्कारी कामरूपिण्यै बीजरूपे नमोऽस्तुते चामुण्डा चण्डघाती च यैकारी वरदायिनी विच्चे चाभयदा नित्यम् नमस्ते मन्त्ररूपिणी धां ह्रीं धूं धूर्जटे पत्नी वां ह्रीं भूं वागधीश्वरी क्रां क्लीं ग्रूं कालिका देवी शां शीं शूं मे शुभं कुरु हुं हुं हुंकाररूपिणी